सना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्ते मौञ्जी भवति ऊर्ध्वै मुञ्जाः पूज्यमेवावरुन्ते चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यधस्वमेधस्वं वृद्ध्यै दुर्गादेवीम्बिका नमः अलङ्कारदीपं दर्शयामि ओम नमो सर्पेभ्यो ये च पृथिवी मनो ये तर्के ये सर्पेभ्यो नमः सर्पदेवं दर्शयामि उत्तरज्योतिः सर्वस्याद्ये सर्वसुजित्ये सर्वमेव देनाः प्रणोति सर्वं जयति उत्तरज्योतिः नमः वाण्ये नमः सर्वगदाय नमः गौर्यै नमः वाराख्यै नमः कमलप्रियायै नमः सरस्वत्यै नमः कमलाय नमः मायाय नमः मातङ्ग्यै नमः पराजितायै नमः सौम्याय नमः सच्चिदानन्दविग्रहाय नमः सामप्रियाय नमः गुरवयाय नमः श्रीमूर्ते नमः श्रीश्वराय नमः महादेव्यै नमः श्रीमान्त्रे नमः देवकार्यमुद्यदायै नमः मुद्यपाणसहस्रापाय नमः चतुर्बाहुशमन्विताय नमः रागल्परूपभाषाढ्याय नमः क्रोधाकाराङ्कुशोज्ज्वलाय नमः मनोरूपेभ्यो बोधनदाय नमः पंचधर्मात्रदायका नमः निचारुणप्रभापूरमक्षत्रशोभिता नमः मुखचन्द्रकणङ्गाम मृगणादिविशेषका नमः मदनत्वरमाङ्गल्ये गृहदोरणलिल्लिकनीयमुजान्विता नमः रत्नग्रेहे चिन्ताकरणमुक्ता फलान्विता नमः दुर्गायै नमः ईशानमूर्ताय उमायै नमः तत्पुरुषोत्तराय गौर्यै नमः मघोरहृदयाय गङ्गायै नमः वामदेवव्याय गणाम्बिकाय नमः सत्योजालमूर्तये अम्बिकाय नमः हृदयाय वामिन्ये नमः शिरसेन्ये नमः शिखायै चक्रिण्ये नमः कवचाय पाधान्ये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते दुर्गादेवीम्बिकायै नमो नमः पञ्चमुखदीपं दर्शयामि सर्वस्याद्ये सर्वसजिद्ये सर्वमेव देनाः प्रणोति सर्वं जयति